ॐ महिन्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्वै गिरहम् अथा वाचः सर्वं स्वमतिपरिणामावधिगृणन् ममापेशस्तोत्रे हरणिरपवादत्परिकरः अतीतः पन्ताणं तव च प्रतदव्यारुत्यायं च विदमविदत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न परममृतं ब्रह्मन् किं वा कपि मम वाणीं भवतः पुनामित्यर्थेऽस्मिन् पुरमतनबुद्धिर्व्यवसितां तवैश्वर्यं यत्तज्जगदु द्वयरक्षा प्रलयकृ त्रयीवस्तु व्यस्तन्ति सृषु गुणभिन्ना सुतनुषुम् अभव्याणामस्मिन् वरदरमणीयामरमणीं विहन्तं व्याक्रोशिं विदगतैहैके जडधियः किमीहत् किं कायस्य खलु किमुपायस्विभुवनम् किमाधारो धाता सृजति किमुपादानयति च अतर्कैश्वर्ये त्वय्यनवसरदुष्टो हतदियः कुतर्कोऽयं कास् किं करयति मोहाय जगतः अजन्मानोरोगा किमवयववन्तोऽपि जलतां मदिष्टाधारं किं कमपि दीर्नाधृत्य भवती अनीशो वा कुर्याद्बुवनजनने कः परितरु यतो वन्दास्वां प्रत्यमरवरसंशेरतयिमे त्रयी साङ्ख्यं योगपशुपतिमतं वैष्णवमिति प्रविन्धे प्रस्थाने परमिदमदपत्यमिति च रुचीनां वैचित्र्यां ऋजुकुटिलनापतजुषां नृणामे भोगम्यस्त्वमतिपयसामर्णव महोक्षत्कट्वाङ्गं परशुरचिनं भस्मपनिनम् कपालं चेति यत्तव भरततन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवत् प्रणीहितां न हि स्वात्मा रामं विषय भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो द्रव्या द्रौवे जगति गदति व्यस्तविषये समस्ते वेतस्मिन् पुरमतनतैर्विस्मितैव सुवञ्जिर्हे विद्वान् खलु ननु दृष्टामुकरतां तवैश्वर्यं यत्तच्च वधुदयरक्षा प्रलयकृत् त्रयी वस्तूव्यस्तन्ति सृषुगुणभिन्ना सुतनुषु अभौव्याणामस्मिन् वरदरमणीयामरमणिं विहन्तं व्याक्रोशिं विदधतैहैके जडधियः किमीह किं कायत् स खलु किमुपायस्त्रिभुवनम् किमाधारोधाता धाता सृजति किमुपादानयति च अतर्कैश्वर्ये त्वय्यनवसरदुस्तो हत कुतर्कोऽयं कांश्चिन्मुकरयति मोहाय जगतः जगतां मदिष्टाधारं किं भव अनीशो वा कुर्याद्गुवनजनने करिकरो यतो मन्दास्त्वं प्रत्यमरवरसंशेरतै मे त्रयी साङ्ख्यं योगपशुपतिमतं वैष्णवमिति प्रविन्नेपस्ताने परमिदमदपत्यमिति च रुचीनाम् वैचित्र्यं दृजुकुटिलनापतजुषां नृणामेको गम्यस्त्वमसि महोक्षकट्वाङ्गं परशुरजिनं भस्मपणिन कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवद्ूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्व ध्रुवमिदं परो द्रव्या द्रव्ये जगति गदति व्यस्तविषये समस्ते ते तस्मिन् पुरमतनतैर्विस्मितैरं स्तुवञ्जिर्हे मित्वा न खलु ननु तवैश्वर्यं यत्तज्जगतु दयरक्षा प्रलयकृत्रयी अभव्याणामस्मिन् वरदरमणीयामरमणि विहन्तं व्याक्रोशिं विदत कि किमीहत् किं कायस्स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादानयति च अतर्कैश्वर्यैत्वय्यनवसरदुस्तोहतदिया कुतर्कोऽयं कांश्चिन्मुकरयति मोहाय जगतः अजन्माणो लोकान् किमवयवन्तोऽपि जगता मदिष्टाधारं किं भव भवति अनीशो वा कुर्याद्गुवणजननेकरिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरतैमे त्रयी साङ्ख्यं योग पशुपतिमतं वैष्णवमिति प्रस्थाने प्रस्ताने परमिदमदपत्यमिति च रुचीनां वैचित्र्यां दृजुकुटिलना प्रणामेको गम्यस्त्वमसि पयसामर्णवैव महोक्षकट्वाङ्गं परशुरजिनं बस्मपनिन कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवद्ब्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्वध्रुवमिदम् करोदौ भूया भूर्वे जगति गदतिर्तविषये समस्ते ते तस्मिन् पुरमतनतैर्विस्मितैवां स्तुवं चिर्हे मित्वा न खलु ननु दृष्टामुदरतां तवैश्वर्यं यत्तच्जगुदयरक्षा प्रलयकृ त्रयीवस्तूयस्तन्ति सृषु गुणभिन्ना सुतनुषु अभूया नामस्मिन् बिहन्तं व्याक्रोशिं विदतैहैके जडदियः किमीहः किं कायस्त खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादानयति च अतर्कैश्वर्यैत्वय्यनवसरतुस्तो हत धियः कुतर्कोयं कंश्चिन्नुकरयति मोहाय जगतः अजन्मानो लोपा किमवयववन्तोऽपि जगता मदिष्टाकारं किं भवमि दीर्णादृत्य भवतीम् अनीशो वा कुर्याद्भुवनजनने करिकरो यतो मन्तास्त्वां प्रत्यमरवरसंशेरतै मे त्रयीसाख्यं योगः पशुपतिमतं वैष्णवमिति प्रविन्नेकस्ताने परमिदमदपत्यमिति च रुचीनां मैचित्र्यां तृजपुटिलनानां पटजुषां नृणामेको गम्यस्वमसि पयसामर्णवैवं महोक्षकट्वाङ्गं परशुरजिनं भस्मपणिनं कपालं चेति यत्तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवत् न हि स्वात्मा विषयमृगतृष्णा भ्रमयति त्वं कश्चित् सर्वं सकलमपरस्त्व ध्रुवमिदं परो द्रव्या द्रव्यै जगति गदतिर्यस्तविषये समस्तेपेतस्मिन् पुरमतनतैर्विस्मितैव स्तुवं जिर्हे मी त्वा न कलु ननु दृष्टा मुकरतां तवैश्वर्यं यत्तच्चगुदयरक्षा प्रलयकृत् त्रयी वस्तु व्यस्तन्ति सृशुगुणभिन्ना सुतविषु ना नामस्मिन् वरदरमणिया वरमणिन् विहन्तं व्याक्रोशिं विदततैहिकेजडियः अयत्नादापाद्य त्रिभुवनमवैरवतिकरम् धशास्यो यद्बाहुनव्रतरणकण्डूपरवशन् शिरः पद्मश्रेणी रचितचरणां होरुभबले स्तिरायास्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्यस्त्वस्तेवम् समधिगत सारम् भुजवनम् फलात् कैलासेऽपि त्वदति वसतौ विभ्रमयतः अलभ्या पाताले पेरसचलिताङ्कुष्टसिरसि प्रतिष्ठा त्वय्यासि द्रुवमुपचितो मुह्यति वरद परमोच्चैरपि सती मदश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरित्वच्छरणयोर्न कस्याप्योन्नत्यै भवति शिरसस्त्वय वनति अखाण्ड ब्रह्माण्ड क्षयचति तदेवासुरकृपा विधेयस्यासिद्धिस्त्रिनयनविशं संवृतवतः सकर्मा तव न पुरतेन विकारोऽपि श्लाव्यो भवनभयभङ्गसिद्धार्ता नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिकाः सपत्यन्नीषत्वं स्मरस्मर्ता व्यात्मानैव शिशुपत्यः परिभवः महीपादाघातं ब्रुजति सहसा संशयपदम् पदं विष्णोर्ब्राह्म्यद्भुजपरिगरु मुहुर्दौर्दौस्तं या ते नितचटा जगद्रक्षायैकं नटसि ननु वामैव विभुतां वियद्व्यापीतारागणगुनितपेनोद्गमरुचि प्रवाहो वारां य जगद्वीपाकारं जलदिवलयं तेन कृतमी त्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रतक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरतो रताङ्गे चन्द्रार्कौरथचरणपाडीशर इति दिदक्षोऽस्ते कोऽयं त्रिपुरतृणमाडं वरविधि विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रभुदियः हरिस्त्रे साहस्रं कमलबलिमादाय यदे कोणे तस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकपरिणतिमसौ चक्रवपुषां त्रयाणां रक्षायै त्रिपुरहर जागर्ति गतां क्रतौ सुप्ते जाग्रत्त्वमसि परयोगे क्रतुमतां क्व कर्म प्रद्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य प्रतिभुवं। श्रुतौ श्रद्धां बद्वा दृढपरिकरत्कर्मसु जनः क्रिया दक्षो दक्ष क्रतुपतिरदिशस्तनुभृतां मृषीणां मार्विज्ञं शरणदसदस्यासुरगणाः क्रतुब्रेशस्पत्त कर्तु श्रद्धा विदुरमपि चारायुगं प्रजानातं ना प्रसवमपितं गतं भूतां मिलमहि शुपुश धनुष्कानिर्यात्वं दिवमपि सपत्राकु प्रसन्तं ते द्यापीत्यजति न मृगव्याधरवसः स्वलावन्या शक्साधु ततनुषमः नाय पुरक्लुष्ट्रं मृष्णापुरमतनपुष्पायुधमपि यदि स्त्रैनं देवीयमनिरतदेहार्दघटनां दवैपामूतयः श्मशानेष्मा क्रीडा स्मरहरपिशाचा सहचरा स्थिता स्थिताभस्मालेपस्रि नृकरोऽपि परिकरः अमङ्गल्यं शीलं तव भवतु नामैव मम तथापि स्मर्तॄणां वरदपरमं मङ्गलमसि मनः प्रत्यचित्ते सविदमवधायात्तमरुतः प्रहृशद्रो माणः प्रमदसलिलोत्सङ्गितदृशः यथा लोक्याह्लादं हृदैवनिमज्जामृतमयी ददत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्वं हुत

णात्योमिति पदं भवत् शर्वो रुद्र पशुपतिरतोग्रस्सह महास्तीमेषाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवाश्रुतिरपि प्रियाया स्मैदानीं प्रणिहित नमस्योऽस्मि भवते न मो प्रियदवदविष्टाय च नमो नमः क्षोदिष्टाय स्मरहर मनिष्ठाय च नमो नमः क्षोदिष्टाय स्मरहर मनिष्ठाय च नमो नमो वर्षिष्ठाय त्रिनयनयविष्टाय च नमो नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमो विश्वपत्तौ भवा नमो नमः चेत्क्लेशवश्यं क्वचेदं क्व च तव गुणसीमुल्लङ्घिनी शश्ववृद्धि इति चकितममन्दीकृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहार असितगिरिसमं स्यात्तज्जलं सिन्धुपात्रे सुरतरुवरशाकाले कनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति निर्गुणस्येश्वरस्य सकलगणवरिष्टपुष्पदन्ताभिधानमलुरुते स्तोत्रमेतच्चकारम् अहरहरणं दूर्झटैः शुद्धचित्तमार्य स भवति शिवलोके रुद्रतुल्यस्तधात्रं प्रचुरकरधनायुं पुत्रवान् कीर्तिमांश्च महेशान्ना परो देवो महिम्नो परा स्तुती अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरोपरम् दीक्षादानं तपस्थितम् ज्ञानं यागादिकान्या महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदशनामाकरु सर्वगन्धर्वराजं शिशुशशिधरमौलेर्देवदेवस्य दासम् सकलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद् दिव्य दिव्यं महिम्न सुरवरमुनिपूज्यं स्वर्गमोक्षयितहेतुं पठति यदि मनुष्य जलिर् व्रजति मृजति शिवसमीपं किन्नरं स्तूयमाण स्तवनमिदमोगं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तं कपङ्कजनिर्गतेन स्तोत्रेण किंबिषहरेण हरप्रियेण कण्ठस्थितेन परितेन समाहितेन सुप्रिणीतो भवति भूतपतिर्महेश आसमाप्तमिदं स्तोत्रम् पुण्यं गन्धर्वभाषितम् अणौपम्यं मनोहारी शिवमीश्वरवर्णनं तव तत्त्वं न जानामि कीदृशो महेश्वरः यादृशो महादेवा तादृशायत् नवोन्न एककालं द्विकालं वा त्रिकालं यः पटेन्नरा सर्वपापविनिर्मुक्ता शिवलोके महीयते इत्येषा वाण्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रिय तं मे सदाशिव श्रीये पुष्पदं तविरचितम्